प्रिय भक्तजनों, भगवान शनि के क्रोध के कारण भक्तों के मन में बहुत ज्यादा घबराहट महसूस होने लगती है। विशेषकर तब जब व्यक्ति शनि की ढैया या फिर साढ़े साती से परेशान हो। भक्तजनों, भगवान शनि न्याय के देवता माने जाते हैं, जो सभी को उनके सही और गलत कर्मों के अनुसार फल देते हैं। शनि के बुरे प्रभाव से व्यक्ति को धन, व्यापार, नौकरी से लेकर वैवाहिक जीवन तक में दिक्कतें आने लगती है। लेकिन अगर शनि मजबूत स्थिति में हो तो उसी व्यक्ति को इन सब क्षेत्रों में लगातार सफलताएं भी दिलाते हैं। इसलिए हम सभी को भगवान शनि की कृपा पाने के लिए यदि उनके मंत्रों का जाप किया जाए तो जीवन के सभी दुख, दर्द व परेशानियां दूर हो जाती हैं और घर में सुख समृद्धि आती है। तो आइए भक्तजनों, भगवान शनि के इस चमत्कारिक मंत्र का 108 बार उच्चारण कर लेते हैं। अगर आपको हमारा ये वीडियो पसंद आया हो तो दिल से एक लाइक और वीडियो को शेयर जरूर करिएगा। साथ ही हमारे चैनल दैविक मंत्र को भी सब्सक्राइब कर लीजिएगा, ताकि आने वाली ऐसी सभी वीडियो आपको सबसे पहले मिल सके। और कमेंट बॉक्स में जय श्री शनिदेव लिखकर अपनी उपस्थिति अवश्य दिखाए। तो आइए भक्तजनों, मंत्र का उच्चारण कर लेते हैं। ओम कोणस्थः पिंगलो प्रभु कृष्णो रोदन्तको यम सूरिः शनिश्चरो मंदः पीपलादेन संस्तुतः। ओम कोणस्थः पिंगलो प्रभु कृष्णो रोदन्तको यम सूरिः शनिश्चरो मंदः पीपलादेन संस्तुतः। ओम कोणस्थः पिंगलो प्रभु कृष्णो रोदन्तको यम सूरिः शनिश्चरो मंदः पीपलादेन संस्तुतः। ओम कोणस्थः पिंगलो प्रभु कृष्णो रोदन्तको यम सूरिः शनिश्चरो मंदः पीपलादेन संस्तुतः। ओम कोणस्थः पिंगलो प्रभु कृष्णो रोदन्तको यम सूरिः शनिश्चरो मंदः पीपलादेन संस्तुतः। ओम कोणस्थः पिंगलो प्रभु कृष्णो रोदन्तको यम सूरिः शनिश्चरो मंदः पीपलादेन संस्तुतः। ओम कोणस्थः पिंगलो प्रभु कृष्णो रोदन्तको यम सूरिः शनिश्चरो मंदः पीपलादेन संस्तुतः। ओम कोणस्थः पिंगलो प्रभु कृष्णो रोदन्तको यम सूरिः शनिश्चरो मंदः पीपलादेन संस्तुतः। ओम कोणस्थः पिंगलो प्रभु कृष्णो रोदन्तको यम सूरिः शनिश्चरो मंदः पीपलादेन संस्तुतः। ओम कोणस्थः पिंगलो प्रभु कृष्णो रोदन्तको यम सूरिः शनिश्चरो मंदः पीपलादेन संस्तुतः। ओम कोणस्थः पिंगलो प्रभु कृष्णो रोदन्तको यम सूरिः शनिश्चरो मंदः पीपलादेन संस्तुतः।
ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः।
ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु
प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो प्रभु कृष्णो रोदन्तको यमः सूरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः।
ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः।
ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः।
ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ कोणस्थः पिङ्गलो भ्रभु कृष्णो रोदन्तको यमः शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः। ॐ
कोणस्थः पिङ्गलो ब्रभु कृष्णो रोदन्तको यम शौरिः शनैश्चरो मन्दः पीपलादेन संस्तुतः